श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य स्कूल ऑफ शास्त्रिक लर्निंग इत्याख्येन शास्त्रविद्या गुरुकुलेन आयोज्यमानायां शास्त्रदीपिकाख्यायां शास्त्रव्याख्यानमालायां समेषां स्वागतम्। अद्य अस्याः व्याख्यानमालायाः 11 तमं व्याख्यानमस्ति। अद्य शास्त्रविद्या गुरुकुलस्य व्याकरण सहायकाध्यापकाः श्रीमत् कार्तिक भागवत महाभागाः उत्तररामायणस्य वाल्मीकी कर्तृकत्वम् इति विषयमधिकृत्य व्याख्यानं करिष्यन्ति। गुरुभ्यश्च ग्रहेभ्यश्च मया बद्धोऽयमञ्जलिः प्रसन्नमनसस्ते मे सत्यां कुर्वन्तु भारतीं। रामो विग्रहवान् धर्मः साधुः सत्यपराक्रमः राजा सर्वस्य लोकस्य देवानाम् इव वासवः। श्री गुरुभ्यो नमः। अवसरार्थं धन्यवादम् आविष्कृत्य गृहीतं विषयम् उपस्थापयितुम् ईहे। तत्र वैयाकरण सिद्धांत लघुमंजूषायां लिंगर्थ निरूपण संदर्भे अपत्नीकस्यापि भीष्मस्य अग्निहोत्रे अधिकारः अस्ति वा न वा इत्ययं विचारः प्रस्तुतः। तत्र च अग्निहोत्रम् इत्यस्य अग्नये हूयते अत्र इति अग्निहोत्रं भवति। अर्थात् विवाहकाले अरणी मंथनादिना यः अग्निः प्राप्यते तत्र संस्कारं विधाय त्रिहितं विभज्य नित्यकर्म अनुष्ठानार्थम् अनुष्ठीयमानं कर्म अग्निहोत्रम् इति पदेन अभिधीयते। तत्र अग्निहोत्रं जुहुयात् स्वर्गकामः इति श्रुत्या स्वर्गोद्देश्यता यस्य स्वर्गकामना यस्य वर्तते सः अग्निहोत्रं नामकं इष्टिं कुर्यात् इत्येतद् अवगम्यते। अतः तथा इदानीम् अग्निहोत्राधिकारत्वम् अनूढस्य भीष्मस्य भवति वा न वा इति विचारस्तत्र प्रस्तुतः। कः होतुम् अर्हति इति पृष्टे अर्थी समर्थो विद्वान् यजेत इति पंक्तिः तत्र श्रूयते। तत्र भीष्मस्य अर्थित्वं समर्थत्वं विद्वत्वं च वर्तते इत्यतः यदि सः स्वर्गकामोऽपि तर्हि अवश्यम् अग्निहोत्रे सः अधिकारी इति उपस्थाप्यत्वेन तत्र गृहीतः अंशः। तत्र पूर्वपक्षसंगत्या अद्य प्रतिपाद्यत्वेन गृहीतः विषयः उपस्थितो भवति। पूर्वपक्षो वर्तते अयज्ञो वा एषः योपत्नीकः इति। तर्हि यः अपत्नीकः सः यज्ञरहितः अर्थात् अग्निः तत्र न भवति इत्याशयः तत्र श्रूयते। किञ्च जातपुत्रः कृष्णकेशी अग्नीनादधीत इति अपरम् अग्न्याधानकर्मणः वाक्यम्। तर्हि जातपुत्रत्वम् इत्येतत् सपत्नीकत्वस्य द्योतकमिति हेतोः अपत्नीकस्य अत्र अधिकारार्हता नास्ति इत्येकम्। अथवा अग्निहोत्रे कर्मणि पत्नीकर्तृक आज्यावेक्षणम् इति किञ्चित् कर्म वर्तते। तत्र स्वर्ग यथा इदानीम् एवं निर्णयः मीमांसकानां यत् कर्म प्रत्येकं भिद्यते तत्तत् कर्मणः वैशिष्ट्यानुसारेण तत्तत् कर्म फलमादधाति सर्वस्य फलं समानं न भवति इति। तर्हि मया यदेव कर्म विहितं तदेव कर्म अपरेणापि कृतं चेदपि तुल्यं फलमेव उत्पद्यते इति नियमः नास्ति। तस्मात् अत्र इदानीं काचित् शङ्का स्यात् पत्नीकर्तृक आज्यावेक्षणं यदि भीष्मेण न कारितं तर्हि तावन्मात्रं न्यूनतया स्वर्गस्तु अवश्यं प्राप्येत परन्तु यः उत्कृष्ट स्वर्गः सः न प्राप्येत इति। परन्तु एवं वक्तुं न शक्यते। मीमांसा दृष्ट्या कर्म साक्षात् फलजनकं न भवति। कर्मणः अपूर्वमिति किञ्चित् उत्पद्यते तेषाम् अपूर्वाणां प्रत्येकं कर्मणा अङ्गभूतेन अपूर्वम् उत्पाद्यते
तेषाम् अपूर्वाणां यः सङ्घातः भवति तन्महापूर्वम् इति कथयितुं शक्यं, तेन अनन्तरं फलमुत्पद्यते इति स्थितिः। अत्र यदि पत्नीकर्तृक आज्यापेक्षणं न जायते तर्हि तन्महापूर्वं न उत्पद्यते इत्यतः स्वर्गस्य प्राप्तिरेव न स्यात् इति क्लेशः। किंच दंपत्योः सहाधिकारः इति अपरमपि वाक्यं श्रुतिस्मृतिसम्बद्धं श्रूयते। अतः एतैः सर्वैः कारणैः भीष्मस्य अग्निहोत्रे अधिकारः नास्ति इति प्राप्तम्। तत्र च रामायणमपि उपोद्बलकं भवति। रामायणस्य उत्तरे काण्डे राजसूययागः रामेण अनुष्ठितः। तत्काले पत्न्याः वियोगः आसीदिति हेतोः पत्न्यास्थाने श्रीरामेण मूर्तिं संस्थाप्य सः यागः सम्पादितः इत्येतत् कथानके श्रूयते। अतः तत्सङ्गत्या तत्र अवाप्तं विषयमादाय पूर्वपक्षस्य दृढीकरणाय उत्तररामायणस्य वाल्मीकिकर्तृकत्वम् अस्ति न वा इत्ययं विचारः प्रस्तूयते। तत्र उत्तररामायणे रावणस्य वृत्तान्तः, ततः अग्रे हनुमतः वृत्तान्तः, अनन्तरं तथैव सीतापरित्यागः, एवमेव लवकुशप्राप्तेः प्राक् शम्बूक इत्यस्य कस्यचित् शूद्रस्य वधः, अनन्तरं सीतापरित्यागः, अश्वमेधयागः, लवकुशानां संपर्कः अश्वमेधयागस्य अन्ते, ततः परं रामपुत्राणां तत्र तत्र राज्याभिषेकः, एवम् अन्ते च ये राम सहोदराः तेषां सर्वेषां इह एतत् शरीरत्यागः इत्येवं क्रमेण उत्तरकाण्डे विचाराः प्रस्तुताः। तत्र राजसूययागसन्दर्भीयः यः प्रसङ्गः रामेण मूर्तिसहित राजसूययागस्य अनुष्ठानमिति, सः अत्र पूर्वपक्षस्य उपोद्बलको भवति। अपत्नीकः भीष्मः अग्निहोत्रे अनधिकारी इत्यत्र। तत्र एषा विचारणा क्रियते, किमिदम् उत्तरकाण्डं वाल्मीकिरचितम् उत इदं प्रक्षिप्तम् इति। तर्हि अस्य सन्देहस्य कः हेतुः इति चेत्, रामो विग्रहवान् धर्मः इति अस्माकं श्रद्धा। तत्र च उत्तरकाण्डे त्रिविधमेवम् आख्यानं दृश्यते। सीतायाः परित्यागः, शम्बूकस्य वधः, एवं लक्ष्मणवधश्च इति। सीतायाः परित्याग प्रसङ्गस्तु प्रसिद्धः। कस्यचित् रजकेन उक्तं वाक्यम् अनुनिशम्य, दूतेन अनुनिशम्य रामः सीतां परित्यक्तवान् इत्येतत्। शम्बूकवधः इति कश्चन अपरः प्रसङ्गः, यत्र शम्बूक इति कश्चन शूद्रः स्वर्गप्राप्तये तपश्चक्रे तम अयं रामः हतवान् इति। तर्हि शूद्रहननं रामेण कृतम् इत्यतः वा हेतोः एतदाख्यायिकावत् तत् वाल्मीकिकर्तृकं न भवितुमर्हति इति द्वितीयः। एवमेव यदा कालः समायातो भवति रामस्य, तत्सन्दर्भे रामकालयोर्ः सम्भाषणं प्रचलति। तदा लक्ष्मणः तत्र द्वारपालत्वेन नियुक्तो भवति, परन्तु तत्र लक्ष्मणेन अपराधमिति तत्सन्दर्भे रामः लक्ष्मणं हन्ति इति रूपेण लक्ष्मणवधश्च रामेण कृतः इति हेतोः एवं त्रिविध आख्यायिकाभिः दुष्टत्वं रामे आपाद्यते, येन रामे या श्रद्धा सा परित्यक्ता भवति इत्यतः बहूनां सांप्रदायिकानां इतरेषाञ्च अभिप्रायः उत्तरकाण्डं न वाल्मीकिकर्तृकम् इति। अतः उत्तरकाण्डस्य वाल्मीकिकर्तृकत्वाभावे राजसूययागः न अस्माकं पूर्वपक्षम् उपोद्बलयति। तर्हि भीष्मस्य अग्निहोत्रे अधिकारः भवितुमर्हति इति प्राप्नोति इति शङ्कायां प्राप्तायां विचारणीयम्। तत्र रामायणस्य नामत्रयं वर्तते। काव्यं रामायणं कृत्स्नं, सीतायाश्चरितं महत्,
पौलस्त्यवधमित्येवं चकार चरितव्रतः इति श्लोकः श्रूयते रामायणे एव। तत्र रामायणमिति एकं, द्वितीयं सीतायाः चरितं, तृतीयं वर्तते पौलस्त्यवधः। पौलस्त्यो नाम रावणस्य नामान्तरमेतत्। तर्हि एतश्रवणमात्रेण पौलस्त्यवध इति श्रवणेन यत्र रावणस्य वधः सञ्जायते तत्र रामायणस्य परिसमाप्तिः। तर्हि रामः रावणवधं कृत्वा राज्याभिषेकमाप्तवान् इत्येतावता रामायणं समाप्यते। अतः युद्धकाण्डान्ते रामायणं परिपूर्णम्, उत्तरकाण्डं न भवितुमर्हति इति काचित् आशंका भवितुमर्हति। तत्र वक्तव्यं पौलस्त्यवधः इत्येतदेव उत्तरकाण्डस्य वाल्मीकिकर्तृकत्वं पोषयति इति। पश्यता पूर्वत्र तावत् रावणस्य वृत्तान्तः कियान् आयाति यत् सीतां सः अपहरति इति। तर्हि सीतापहरणमात्रेण यदि रामः गत्वा रावणं हन्ति तर्हि एतत् आन्तरिकक्लेशः जायते, अर्थात् वैयक्तिकद्वेषम् अनुनिशम्य रामः रावणं हतवान् इति भविष्यति। तर्हि उत्तरकाण्डम् अत्र द्रष्टव्यम्। उत्तरकाण्डे प्रथममेव 34 सर्गैः, आदितः 34 सर्गैः अयं विचारः प्रस्तुतः यद् रावणः कथमासीत् इति। यतो हि रावणस्य हननान्ते पूर्णं जगत् सन्तोषमवाप्तम् इति अस्माभिः कथायां श्रूयते। यदि तावत् रावणस्य पूर्ववृत्तम् अस्माभिर्नैव अवगम्येत तर्हि किमर्थं वा पूर्णं जगत् सन्तोषमवाप्तवत्? अतः एतत् कारणेन अवगम्यते पौलस्त्यस्य पूर्णवृत्तान्तस्य उत्तरकाण्डे वर्तमानत्वात् अवश्यम् इदं रामायणस्य उत्तरकाण्डमपि वाल्मीकिरचितमेव भवेत् इति। अन्यथा वाल्मीकेः ऋषेरुपरि एव प्रमादक्लेशः। यतो हि तेन चित्रितः नायकः परस्पर आन्तरिकद्वेषकारणेन कञ्चित् रावणं ब्राह्मणं हतवान् इति क्लेशापत्तिः। अतः तत्क्लेशपरिमार्जनाङ्गत्वेन अवश्यम् इदं वाल्मीकिकर्तृकम् इति वक्तव्यम्। अपरञ्च सीतायाश्चरितम् इति नाम वर्तते। स्त्रीणां चरित्रे विषयद्वयम् अत्यन्तं प्रधानं भवितुमर्हति। एकम् उत्कृष्टस्थितिप्राप्तिः, अपरं स्त्रीत्वस्य परिपालनया पुत्रादीनां सम्प्राप्तिः। स्त्रीणाम् अत्यन्तं सन्तोषस्य अयं सन्दर्भः। एतस्य सन्दर्भस्य विवरणं यद्यपि राज्यावाप्तिरित्येतद् युद्धकाण्डान्ते सम्पन्नं सा राज्ञी जाता इति, परन्तु परिपूर्णता न जायते यदि उत्तरकाण्डं न भवति। यतो हि लवकुशयोरुत्पत्तिः तस्याः मातृत्वस्य सम्पत्तिरित्येतत् तावत् उत्तरकाण्डे एव निरूपितमिति हेतोः उत्तरकाण्डम् अवश्यं वाल्मीकिरचितं भवेत्, येन सीतायाश्चरितम् इत्येतत् आपूर्णं भवति। रामायणमिति च वर्तते। रामस्य अयनम् इत्यनेन न अवश्यं तस्य उत्पत्तेरारभ्य लयपर्यन्तः विषयः अवश्यं वक्तव्यः। सतः लयविभागः उत्तरकाण्डे एव वर्तते। अतः तस्यापि वाल्मीकिकर्तृकत्वं वक्तव्यम् इत्येवं मंगलश्लोक अर्थात रामायणस्य नामकरणमेव दृष्ट्वा अस्माभिरवगन्तुं शक्यते। अतः भीष्मः अनधिकारी इति। द्वितीयः हेतुर्वर्तते संक्षिप्त रामायणमादाय वाल्मीकिः पूर्णं रामायणम् अरचयत्। संक्षिप्त रामायणे च 100 श्लोकेषु अन्ते रामः राज्याभिषिक्तः अभूत् इत्यत्रैव परिसमाप्तिर्भवति। एतद् दृष्ट्वा तर्हि कथमम् अनुमातव्यम् उत्तररामायणं वाल्मीकिकर्तृकम् इति? यतो हि यदेव मूलमादाय रचितः अयं ग्रन्थः तस्मिन् मूले एव अयम् उत्तरभागः यदि न वर्तते तर्हि कथम् अस्य वाल्मीकिकर्तृकत्वं स्यात्? तर्हि इदं प्रक्षिप्तम् इति शङ्का। तदा उच्यते सम्यक् द्रष्टव्यं संक्षिप्तरामायणं, यतो हि तत्र युद्धकाण्डं वर्णितं महर्षिणा नारदेन एकेन श्लोकेन। तर्हि योऽयम् एकश्लोकः नारदात् सम्प्राप्तः वाल्मीकेः सः एव एककाण्डपर्यन्तं सम्पन्नः चेत् ततः परं कथं रामराज्यमासीदित्येतत् 7 श्लोकेषु वर्णितम्।
तर्हि सप्तश्लोकानां वर्णनार्थम् एकखण्डं यावत् उल्लेखः न भवितुमर्हति इति तु अस्माभिः अनुमातुं नैव शक्यते। अतः एकश्लोकः एव एककाण्डतां सम्पन्नश्चेत् इमे सप्तश्लोकाः अवश्यम् उत्तरकाण्डत्वेन भवितुमर्हन्ति इति हेतोः संक्षिप्तरामायणमपि उत्तररामायणस्य वाल्मीकिकर्तृकत्वे उपोद्बलकमेव भवति इति वक्तव्यम्। ततः अग्रे पुनः शङ्का, महाभारते द्विः रामायणस्य उल्लेखः वर्तते। रामायणस्य आख्यायिकायाः विवरणं महाभारते द्विः भवति। तर्हि यदि तत्र महाभारते द्विः कथनसन्दर्भे उत्तररामायणम् उल्लिखितम् अभविष्यत् तर्हि इदं उत्तरकाण्डं वाल्मीकिकर्तृकमिति वक्तुं शक्यते इति पूर्वशङ्का। यतोहि वनपर्वणः तीर्थयात्रापर्वणि हनुमान् भीमम् एतम् आख्यायिकां श्रावयति। तत्प्रसंगे हनुमता न उत्तरकाण्डस्य लेशोऽपि स्पृष्टः। किंच तथैव द्रौपदी अपहरणपर्वणि मार्कण्डेय महर्षिः धर्मराजं प्रति पूर्णस्य रामायणस्य आख्यायिकायाः श्रावणं कारयति। 20 सर्गैः अयं विचारः प्रस्तुतः मार्कण्डेय महर्षिणा। अत्रापि मार्कण्डेय महर्षिणा राज्याभिषेक संदर्भे एव पूर्णता नीता, न तु उत्तरकाण्डस्य विषये विचारः कृतः। एतेनापि हेतुना अवश्यम् अवगन्तुं शक्यते उत्तरकाण्डं न वाल्मीकिकर्तृकम् इति चेत् न। तेनैव मार्कण्डेय महर्षिणा कथायाः आरम्भे एव रावणस्य इतिवृत्तस्य विवरणं कृतम्। आदितः अन्तपर्यन्तं यद्विवरणं रावणस्य जन्मनः आरभ्य सः कथं दुष्टः इत्येतस्य विवरणं मार्कण्डेय महर्षिणा आख्यायिकायाः आरम्भे एव कृतम्। यदि एतत् मार्कण्डेय महर्षेः वाक्यं साधु भवेत् तर्हि अवश्यम् उत्तरकाण्डं तेन वीक्षितं स्यात्। यदि उत्तरकाण्डं वाल्मीकिकर्तृकं न भविष्यत्, प्रक्षिप्तं इदानीन्तनकाले यदि, तर्हि कथं वा मार्कण्डेय महर्षिः रावणविवरणं प्राप्तवान् इति सन्देहः। अतः मार्कण्डेय महर्षेः एतदाख्यानकथनशैली दर्शनेन अस्माभिरवगन्तुं शक्यते उत्तररामायणमपि वाल्मीकिकर्तृकं भवेत्। किञ्च पद्मपुराणे, पद्मपुराणमित्येतत् विष्णोः अवतारस्य विवरणभूतं किञ्चित् पुराणं। तस्मिन् पद्मपुराणे पातालखण्डे 68 सर्गं यावत् रामायणस्यैव विचाराः समायान्ति। यद्यपि अन्येष्वपि सर्गेषु काण्डेषु रामायणस्य 3 उल्लेखः वर्तते 3 स्थानेषु, तथापि अतिशयिततया पातालखण्डे तावत् 68 श्लोकैः रामायणस्य विवरणं वर्तते। तत्र उत्तररामायणीय प्रसंगानाम् उल्लेखः दृश्यते इति हेतोः अवश्यं पद्मपुराणेनापि वयम् अस्माभिः अवगन्तुं शक्नुमः यत् इदम् उत्तरकाण्डमपि वाल्मीकिकर्तृकम् इति। किञ्च पुराणेषु महत्पुराणं भवति स्कन्दपुराणम्। 18 पुराणे तु बृहत्पुराणमिति अवगम्यते। तत्र वैष्णवखण्डे अयोध्या माहात्म्यम् इत्येकः विषयः आरभ्यते। तस्मिन् अयोध्या माहात्म्य पर्वण्यपि भगवता व्यासेन उत्तरकाण्ड सहितस्यैव रामायणस्य उल्लेखः कृतः इत्यपि हेतोः अवश्यम् उत्तरकाण्डं वाल्मीकिकर्तृकम् इति वक्तव्यम्। किञ्च भवद्भिर्यदि रामजन्मभूमेः न्यायालयस्य अन्तिमनिर्णयः पठ्यते, तत्रापि स्कन्दपुराणमेव अत्यन्तं समर्थकत्वेन एतस्य रामभूमित्वं प्रकटयति इत्यत्र तत् प्रमाणत्वेन स्वीकृतमस्ति। तस्मात् हेतोः अवश्यम् उत्तररामायणं वाल्मीकिकर्तृकं भवेत् इति। तत्र पुनरपि शङ्का, वाल्मीकिः यदि एतद् रचितवान् तर्हि वाल्मीकेः या शैली सा शैली अग्रेपि अनुवर्तेत। सा न
दृश्यते इति। यथा तत्र नामकरण संदर्भे वाल्मीकिः किं करोति, तस्मिन् काण्डे के विषयाः इति विज्ञाय तदेव नामकरणाङ्गत्वेन नियोजयति। यथा प्रथमतया बालकाण्डं, ततः अग्रे अयोध्याकाण्डम्, अरण्यकाण्डं, किष्किन्धाकाण्डं, सुन्दरकाण्डं, युद्धकाण्डम् इत्यादि। इत्येवं नामकरणस्य या शैली वाल्मीकेः सा अग्रे न दृश्यते। उत्तरकाण्डमिति वदति, यत्र च नामकरणे कोऽयं विषयः अस्मिन् काण्डे प्रतिपाद्यः इत्येतत् नावगम्यते। अतः शैली व्यत्यासेन इदम् अवगच्छामः यत् एतत् प्रक्षिप्तं न तु वाल्मीकि कृतम् इति। परन्तु अत्र उत्तरं दातव्यं। यथा मया पूर्वमुक्तम्, उत्तरकाण्डे एकः विषयः इति नास्ति। आदौ रावणस्य वृत्तान्ततः आरभ्य अन्ते रामविलयपर्यन्ताः विषयाः तत्र अवशिष्टाः आयान्ति। तथा सति इदानीं किं पौलस्त्यविवरणं पौलस्त्यकाण्डमिति दास्यामो वा, अथवा रामनिर्याणकाण्डमिति दास्यामो वा, किं नाम क्रियते इति क्लेशः। अतः ये सर्वे विषयाः पूर्वमुपात्ताः, यत्र च रामस्य राज्याभिषेकः सम्पन्नः, ततः उत्तरं सम्पद्यमानाः प्रतिपद्यमानाः सर्वेपि विषयाः इह संग्रहीताः इत्यतः अस्य नामकरणं कृतम् उत्तरकाण्डमिति। अतः नामकरणशैली व्यत्यासः इति शङ्कापि न कर्तव्या। किञ्च एकः श्लोकः वर्तते यः उत्तरकाण्डस्य वाल्मीकिकर्तृकत्वं प्रतिपादयति। 24,000 श्लोकानाम् उक्तवान् ऋषिः, तथा सर्गशतान् 5 षट्काण्डानि तथोत्तरम् इति। तत्र स्पष्टं पश्यन्तु, षट्काण्डानि तथोत्तरम् इति पङ्क्तिर्वर्तते। तर्हि काण्डषट्कम् उत्तरकाण्डेन संवलितम् अलिखत् इत्यर्थः सम्पद्यते। तस्मात् एतत् कुत्र वर्तते तर्हि? एतत् अन्येन लिखितं नास्ति, बालकाण्डे एव चतुर्थसर्गे 2 श्लोकः। तर्हि रामायणस्य अन्तर्गतः एव अयं श्लोकः उपोद्बलयति यत् उत्तरकाण्डमपि अवश्यं वाल्मीकिकर्तृकमेव भवेत्। तस्मात् वाल्मीकिकर्तृकत्वात् अयोध्या अर्थात् राजसूययागः यः रामकर्तृकः इति वृत्तान्तः वर्तते, सः पूर्वपक्षस्य अवश्यम् अनुकूलः एव भवति। तर्हि तत्रत्याः वृत्तान्ताः कथं तर्हि नेतव्याः इति प्रश्नः अवशिष्यते। यथा प्रथमः वृत्तान्तः उक्तः सीतापरित्यागः इति। तत्र अस्माभिः कस्यचित् वृत्तान्तस्य चिन्तनं कथं विधीयते, इदानीन्तनस्थितिम् अस्माकबुद्धिमत्तां च अवलम्ब्य तस्य विषयस्य विचिन्तनं चिन्तनं वा विधीयते। परन्तु अस्माभिः रामायणस्य विषये यदा विमर्शः कर्तव्यः, तदानीं रामायणस्य काले यः धर्मः तस्य विषयेपि अवश्यं चिन्ता कर्तव्या। तर्हि किं पत्नीत्यागः धर्मो वा इति प्रश्नः स्यात्। तथा वक्तुं नेष्यते। तत्र भवन्तः उद्घाट्य यदि पश्यन्ति, सीतापरित्यागः उत्तरकाण्डे 42 सर्गादारभ्य 250 सर्गपर्यन्तं मध्यभागे वर्तते। तत्र यदि उद्घाट्य अस्माभिर्दृश्यते तर्हि यः दूतः रजकस्य वाक्यम् अर्थात् रामं प्रति निवेदयति, तत्सन्दर्भीय वाक्यानि यदि वयं पश्यामः, वाल्मीकिमुखान् निर्गतानि तानि वाक्यानि यदा पश्यामः, तदा अवगम्यते देशे सीतायाः विषये कथं परिज्ञानमासीत्। यत् एतस्य अयमाशयो न रामः सीतायाः विषये दोषमनस्कः आसीत् इति विषयो न, यतोहि तेन अवश्यमेव युद्धकाण्डान्ते सीतायाः अग्निप्रवेशः यदा जातः, एतदपि स्पष्टं ज्ञातव्यं, परीक्षा नास्ति सा। रामायणम् उद्घाट्य दृश्यते चेत् सा सीतायाः अग्निप्रवेशः न तु परीक्षा। तर्हि तस्मिन् प्रसंगे यदा देवाः समागताः, ततः परं रामः स्वयं ब्रवीति यत् सीता मम आत्मत्वेन स्थिता इति। तर्हि अहं सीतायाः भिन्नो न इति कथयत्र
रामेण तत्र सम्यगेव विव्रियते यत् अहं सीतायाः विषये कलङ्कज्ञानवान् न इति। अतः स तु सीताम् अवश्यं सात्विकया मनसा तस्याः शुद्धत्वम् अवश्यं जानाति, अथापि लोकनिन्दा न सोढुं शक्या। यतोहि सीता केवलं रामस्य पत्नी न, रामः न केवलं सीतायाः पतिः। तत्र पतिधर्मापेक्षया अपि परः कश्चन धर्मः वर्तते, राजधर्मः। अतः एव वयं वदामः रामो विग्रहवान् धर्मः इति। तर्हि तादृशेन रामेण अवश्यं राजधर्मः पालनीयः। तर्हि तस्मिन् सन्दर्भे कोऽयं राजधर्मः इति पृच्छते राज्ञीत्वम् इत्येतत् सम्पूर्णस्य राज्यस्य मातृस्थानं भवति। तस्याः तत्र इदानीं सीतायाः विषये कलङ्कः इति विचिन्तनीयं नास्ति। तस्याः यः स्थानं वर्तते तस्य स्थानस्य विषये कलङ्कता आगता। तर्हि कलङ्कः यदुपरि आकृष्टः सः तत् स्थाने उपवेशनं नार्हति इति धिया रामेण सीता परित्यक्ता। तर्हि परित्यक्ता इत्युक्ते तर्हि इदानीन्तन जगति यथा पत्नीत्यागः इत्युक्ते यथा भवति तथा तु न कृता रामेण। रामः तस्याः योग्यस्थानम् अनुनिशम्य लक्ष्मणेन सह तत् स्थानं प्रति सीतां प्रापितवान्। तर्हि अत्र पतिधर्मः अवश्यमेव पालितः। अतः सीतायाः परित्यागप्रसङ्गमादाय न अस्माभिः रामे कलङ्कारोपपूर्वकम् उत्तरकाण्डस्य वाल्मीकिकर्तृकत्वाभावः वक्तुं शक्यः। अपरः वर्तते शम्भूकवधदृष्टान्तः। तत्र एवं श्लोकः वर्तते, शूद्रयोन्यां प्रसूतोऽस्मि शम्भूको नाम नामतः देवत्वं प्रार्थये राम इति तत्र श्लोकः। यदा रामः आगत्य तं पृच्छति शम्भूकं तदा एष श्लोकः तेन उक्तः। तस्मात् प्राक् कश्चन प्रसङ्गः वर्तते। कस्यचित् ब्राह्मणस्य हननं सम्पन्नं, तस्य हननस्य कारणं रामः एव इति सः ब्राह्मणः तस्य पुत्रस्य हननानन्तरं मरणानन्तरम् आगत्य दूषणं कृतवान्। तर्हि अस्मिन् सन्दर्भे रामः अष्टानां विदुषां मण्डले तत् यत्र च नारदोऽपि वर्तते तत्र निरीक्षणं विधाय तदा तेन अवगतं यत् अस्य कारणं राज्ये सम्पद्यमानः कश्चन धर्मः अधर्मः इति। तर्हि अत्र एवं न चिन्तनीयं कश्चन तपः कृतवान् तेन कारणेन ब्राह्मणाः मृताः अतः रामः गत्वा तं हतवान् इति एवं न चिन्तनीयं। तत्र यदि ब्राह्मणहननमेव तस्य तपसः उद्देश्यं स्यात् तर्हि एकः न हतः अभविष्यत्, सर्वे ब्राह्मणाः मृताः अभविष्यत्। तथा तु न जातम्। तत्र विवक्षितः अंशः अयं वर्तते, न मिथ्याहं वदे राम देवलोकजिगीषया इति तस्य पंक्तिः शम्भूकस्य। रामः गत्वा यदा पृच्छति तदा सः वदति, सशरीरम् अहं स्वर्गलोकं जित्वा स्वर्गाधिपत्यप्राप्तये तपस्करिष्यामि, तदर्थं मम अयं तपः इति। तत्र सः कथं तपश्चक्रे इत्युक्ते कठिनम्, अर्थात् शिरः अधः कृत्वा पादौ च उपरि कृत्वा वृक्षे डोलायमानस्तपश्चक्रे अतिनं कठिनं। तस्य दुष्टतपसः कारणेन, अर्थात् तपः दुष्टमिति न वदन्नस्मि, तपसः यद् उद्देश्यभूतं सशरीरं स्वर्गप्राप्तिः तादृशस्य कारणेन, किञ्च सः मोक्षमपि इच्छति स्म, तादृशस्य कारणेन देशे अधर्माधिक्यात् एषः क्लेशः जायते इति अनुनिशम्य रामः शम्भूकं हतवान्। अत्र शम्भूकः इति शूद्रः इति कृत्वा तस्य हननं कृतमिति न चिन्तनीयम्। अर्थात् शूद्रः तपः न कुर्यात् अतः तत्र हननं कृतम् इति तु चिन्तनम् अत्यन्तं दुष्टं भवति। यतोहि तत्र मातङ्गमहर्षिः तपःप्रभावेण महर्षित्वं प्राप्तवान्, यद्यपि जन्मना शूद्रः इति आख्यायिका तस्मिन्नेव रामायणे वर्तते। अतः अत्र शूद्रत्वं तस्य हननस्य कारणं न, किं तर्हि कारणम्, उद्दिष्टं यदस्ति तपसः फलत्वेन यदुद्दिष्टं तस्य अधर्मरूपत्वात् धर्मपालनार्थं रामेण तस्य हननं कृतम्
किंच रामः अस्माभिः विग्रहवान् धर्मः अवतारः इति यदा परिगण्यते तदानीं कर्तृकं यद् हननं तद् मोक्षकारकमेव तस्य अभूत् इत्येव तत्र परिगणयितुं शक्यम्। अतः शम्भूकवधः न अत्र क्लेशं जनयति। तृतीयः वृत्तान्तः वर्तते लक्ष्मणवधः। तत्र मया यथा उक्तं कालः यदा रामेण सह पर्यालोचनायाम् उपविष्टः तस्मिन् सन्दर्भे अयं नियमः आसीत् यः तद् वाक्यं शृणोति सः हन्तव्यः इति, मरणदण्डनं तस्य विधातव्यम् इति। तस्मिन् सन्दर्भे लक्ष्मणः तत्र द्वारपालत्वेन नियुक्तः यतः रामः चिन्तयति सः आप्तः इति। तर्हि तस्य पूर्वतन व्यवहारं दृष्ट्वा तस्मिन् अत्यन्तं श्रद्धदानः रामः तं तत्र द्वारपालत्वेन निवेशयति। तत्र दूर्वासे आगते दूर्वासस्य शापादि इत्यादि वृत्तान्ताः वर्तन्ते। तत्सन्दर्भे अयं लक्ष्मणः अन्तः प्रविशति अन्तःपुरम्। अतः तत्र इदानीं पूर्वं तु राजाज्ञा वर्तते यः एतद्वाक् शृणोति सः मरणदण्ड्यः इति। तर्हि अस्यावस्थायां तर्हि राज्ञा धर्मपालनम् अवश्यं कर्तव्यं। मम अनुजः इति विधाय एतत् न क्रियते चेत् राजधर्मः पालितो न भवति। तस्मात् हेतोः मरणदण्डनं राज्यभ्रष्टता इत्येतत् द्वयमपि समानम् इति विज्ञाय लक्ष्मणं राज्यभ्रष्टम् अकरोत्। अग्रे च लक्ष्मणः स्वयमेव सरयूनद्यां स्वात्मानं लीनम् अकरोत् इति वृत्तान्तः। तस्मात् एतैः हेतुभिः पूर्वोक्तैः रामे दोषारोपः संभवति इति हेतोः उत्तरकाण्डस्य वाल्मीकिकर्तृकत्वा भावस्तु वक्तुं न शक्यः। इत्येवञ्च पूर्वपक्षः दृढः जातः यत् सपत्नीकः एव यज्ञे अधिकारी न तु अपत्नीकः भीष्मः इति। एवं प्राप्ते साक्षात् तत्र मीमांसकस्य पूर्वपक्षाः उत्तरपक्षाः न उच्यन्ते, सिद्धान्तः एव। तत्र भीष्मस्य अग्निहोत्रे अधिकारः अस्ति इत्येतत् तत्र मञ्जूषायां सिद्धान्तितः अंशः। कुतः इति चेत् अष्टविध मैथुनेच्छा रहितः यः भवति सः ऊर्ध्वरेतः इत्यनेन पदेन विधीयते। यस्य ऊर्ध्वरेतस्त्वं भवति सः तादृशे कर्मणि अधिकारी भवितुमर्हति इति तत्र निर्णयः कृतः। अस्य अयमाशयः नास्ति यत् अस्मिन्नपि युगे कश्चन इदानीं अग्निहोत्रं कर्तुम् इच्छति, यस्य विवाहो न जातः सः कुर्यात् इति। किन्तु तत्र स्पष्टमुल्लिखितम् अष्टविधमैथुनेच्छा राहित्येन यस्य ऊर्ध्वरेतस्त्वं सम्भवति सः एव तत्र अधिकारी इति। भीष्मस्य तत्त्वं तु महाभारतक आख्यायिकया अवश्यम् अवगम्यते। अतः भीष्मस्य अधिकारत्वं तत्प्रसङ्गे सम्पादितम्। इत्येवं प्राप्तावसरः अहं भवतां पुरतः विचिन्तितान् अंशान् आदाय उत्तरकाण्डस्य वाल्मीकिकर्तृकत्वं भवतां विषयमन्थनार्थत्वेन उपस्थापितवान्। दोषाः स्युः कदाचित्, तान् सर्वान् भवन्तः परिशील्य निर्णयार्थम् अग्रे सरन्तु इति वदन् अवकाशार्थं धन्यवादं च विकीर्य व्यापारात् विरमामि। धन्यवादाः। धन्यवादाः। अत्यन्तं मनोहरम् आसीत्। अनेनापि ज्ञायते यद् यथा वा अत्र डिसिप्लिनरी अथवा इंटरडिसिप्लिनरी द्वेधापि अत्र उपयोक्तुं शक्यते। तादृशं रिसर्च भवति इत्यत्र एतादृशवाक्यार्थः तत्र इदं व्याख्यानं तत्र एकम् उदाहरणमिति वक्तुं शक्यते। यत्र व्याकरणगतः अंशः वस्तुगत्या आरब्धः, तत्र मीमांसा न्यायः कश्चित् प्रवेशितः, तदुत्तरं तस्य आधारभूतं भवति इतिहासः। तत्र च पुनः उपष्टम्भकतया न्यायाः उदाहरणानि च उच्यन्ते पुराणात् इति बहूनां शास्त्राणां च तत्र पर्यालोचनेन अन्ते तत्र सिद्धान्तः तावत् साधितः विद्यते इति अत्यन्तमिदं उत्कृष्टम् उदाहरणं भवति कथं तत्र विचारः अनन्तरं गवेषणं च कर्तव्यम् इत्यत्र। अतः इदम् अत्यन्तं समीचीनम् आसीत्। एतादृश उपक्रमेषु अस्मान् प्रोत्साहयन्तः सर्वदा विद्यन्ते
अस्माकं सञ्चालकाः आचार्य पराग जोशी महाभागाः एवमेव अस्माकं कुलगुरवः आचार्य पिन्ना मधुसूदन महाभागाः अस्मिन् सन्दर्भे तेभ्यः अपि धन्यवादाः वितीर्यन्ते। पराग सर सन्ति वा? तर्हि शान्तिमन्त्रेण अद्यतन व्याख्यानस्य परिसमाप्तिं कुर्मः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। धन्यवादाः।